శ్రీ గురుభ్యో నమః. ఓం నమః శివాయ. శ్రీ శివ అష్టోత్తర శతనామ స్తోత్రం. శివో మహేశ్వర శంభు పినాకీ శశిశేఖరః వామదేవో విరూపాక్ష కపర్దీ నీలలోహితః శంకరः శూలపాణిశ్చ ఖట్వాంగీ విష్ణువల్లభः సిపివిష్టోऽంబికానాథः శ్రీకంఠో భక్తవత్సలः భవः సర్వస్త్రిలోకేశः సితికంఠः శివాప్రియः ఉగ్రः కపాలీ కామారిः అంధకాసురసూదనः గంగాధరో లలాటాక్షः కాలకాలः కృపానిధిः భీమः పరశుహస్తశ్చ మృగపాణిర్జటాధరः కైలాసవాసీ కవచీ కఠోరస్త్రిపురాంతకः వృషాంకో వృషభారూఢో భస్మోద్ధూళితవిగ్రహः సామప్రియः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरिशो गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वी गिरिप्रियः कृत्तिवासाः पुरारातिर्भगवान् प्रमदाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्भुज्ञो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुरजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः। एवं श्रीशम्भुदेवस्य नाम्नामष्टोत्तरं शतम्।